आचरणं कुर्मः। ॐ विश्वानि देवसुवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवम् तोष्टुयमानोऽप्यगुणो विधुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे चतुस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अत्र तावत् आदौ अस्माभिः सूत्रं पठितं कर्मणि भृतौ इति। कर्मशब्दे उपपदे करोतेः टः स्यात्। ट इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। ततः कर्मकरो भृतकः इति उदाहरणं साधितम्। भृत्यर्थः तु यदा न भवति तदा तु अण् एव भवति। कर्मकारः सः तु अन्यः भवति इति दृष्टम्। ततः टप्रत्ययस्य कश्चन निषेधः पठितः। न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु नाम एषु उपपदेषु सत्सु हे हेत्वादिषु हेतुताच्छील्यानुलोमेषु इत्यनेन इत्येतेषु अर्थेषु प्राप्तः यः टप्रत्ययः तस्य टप्रत्ययस्य निषेधः क्रियते। अतः तत्र अण् एव भवति, ट न भवति। अतः शब्दं करोति इति शब्दकारः, श्लोककारः, कलहकारः, गाथाकारः, वैरकारः, चाटुकारः, सूत्रकारः, मन्त्रकारः, पदकारः इमानि उदाहरणानि अत्र दृष्टानि। एवम् अत्र सविस्तरं काचित् चर्चा अपि प्रवृत्ता। एतावान् विषयः गते पाठे पठितः। एषः अस्माकं क्रमे चतुस्त्रिंशः पाठः आसीत् पूर्वकृदन्तप्रकरणस्य। अधुना तावत् अस्य पूर्वकृदन्तप्रकरणस्य पञ्चत्रिंशः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना पठामः। तदेवं स्तम्भशकृतोरिन् इति अस्ति। स्तम्भशकृतोः इति सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। क्षणमेकम्। स्तम्भशकृतोः इन् इति विधीयमानं प्रथमान्तं भवति। क्रियो हेतुदाच्छील्यानुलोमेषु इति सूत्रं कर्मण्यण इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि एतत् सर्वम् अनुवर्तते। ततः धातोः प्रत्ययः परश्च। एते
अधिकाराः च अत्र सम्बद्धाः भवन्ति। तत्र सूत्रस्य अर्थस्य पूरणाय किञ्चन वार्तिकम् अत्र पठ्यते। वार्तिकमपि पठिष्यामः। ततः पूर्वं सूत्रं यावत् अस्माभिः दृष्टं तस्य कः अर्थः स्यात् इति चेत् हेत्वर्थे गम्यमाने ताच्छील्यार्थे गम्यमाने आनुलोम्यार्थे च गम्यमाने तत्र स्तम्भ इति कर्मण्युपपदे शकृत् इति च कर्मण्युपपदे कृ धातोः इन् इति प्रत्ययः भवति इति केवलस्य सूत्रार्थस्य एतावान् अर्थः भवति। यदा अत्र वार्तिकमपि युक्तं भवति तदा किञ्चित् सूत्रार्थे वैलक्षण्यं जायते अथवा एवं कथयामि चेत् यत् सूत्रार्थः किञ्चित् परिवर्तितः भवति। तर्हि यः सूत्रार्थः अधुनैव मया कृतः तत्र एतद्वार्तिकम् अधुना योजयामः। किमुक्तं व्रीहिवत्सयोरिति वक्तव्यम् इति अस्ति। हम्म? नाम स्तम्भ अपि च शकृत् इति अनयोः द्वयोः उपपदयोः सतोः इन् इति प्रत्ययः यदि भवति तर्हि तत्र व्रीह्यर्थे अपि च शकृदर्थे गम्यमाने एव भवति इति वार्तिकस्य अर्थः। तत्रापि च यथासङ्ख्यं पुरस्कृत्य सम्बन्धः भवति। अर्थात् प्रथमः अस्ति स्तम्भशब्दः, तस्य सम्बन्धः अस्ति प्रथमेन व्रीहि इति शब्देन। सूत्रे द्वितीयः शब्दः अस्ति शकृत् इति, तस्य वार्तिके विद्यमानेन वत्स इति द्वितीयेन शब्देन सह सम्बद्धः अस्ति। समीचीनम्। अतः यदा तु स्तम्भ इति उपपदं भवति तदा कृ धातोः व्रीह्यर्थे गम्यमाने एव इन् प्रत्ययः भवति। हेतुताच्छील्यानुलोम्यार्थाः प्रसिद्धार्थाः ते तु युक्ताः भवन्त्येव अत्र, परन्तु अतिरिक्तोऽपि कश्चन अर्थः अत्र युक्तः भवति। सः अस्ति तत्र व्रीह्यर्थः। अपि च शकृत् इति उपपदे सति कृ धातोः इन् प्रत्ययः वत्सार्थे गम्यमानः वत्सार्थे भवति। हेतुताच्छील्यानुलोमेषु इति अन्ये ये अर्थाः तेऽपि युक्ताः भवन्ति, परन्तु अभिनवः अथवा नूतनः कश्चन अर्थः अत्र युक्तः भवति। एतदर्थद्वयं विहाय अन्यस्य कस्यचित् अर्थे अत्र एषः इन् प्रत्ययः न भवितुम् अर्हति। तद् यदा उदाहरणं भवन्तः द्रक्ष्यन्ति तदा ज्ञायते। तर्हि पश्यन्तु किमस्ति अग्रे उदाहरणम्। स्तम्भकरिर्व्रीहिः इति अस्ति। हम्म? तत्र स्तम्भं करोति इति विग्रहे स्तम्भ इति उपपदे अथवा स्तम्भ अम् इति कर्मण्युपपदे कृ धातोः इन् इति प्रत्ययः भवति।
स्तम्भ कृ इन् इति स्थिते कृ इत्यत्र यः अस्ति ऋ इति वर्णः तस्य गुणः भवति। क्षणं रिकार्ड् स्थापितमस्ति। हा, तस्य गुणः भवति, रपरसन् प्रवर्तते, अतः स्तम्भ कर इन्। अम् इत्यस्य तु सुबोधातु प्रातिपदिक इत्यनेन लोपः भवत्येव, अतः स्तम्भ कर इन् स्तम्भ करि, हा, इन् इति प्रत्ययस्य इ इत्येव अवशिष्यते, नकारस्य तु इतु संज्ञा भवति हलन्त्यम् इत्यनेन। नित्करणं च नित्यादिर्नित्यम् इत्यनेन स्वरार्थम् अस्ति, तत् स्वरप्रकरणे स्फुटी भविष्यति। अतः प्रकृते स्तंभ कर इ स्तंभ करी, ततः विभक्ति प्रयोगः भवति, विभक्तिकार्यं भवति, सुप्रत्ययः आगच्छति, स्तम्भकरिः इति रूपं सिद्धं भवति। हरिशब्दस्य रूपाणि यथा भवन्ति तद्वदेव अत्रापि रूपाणि भवन्ति, स्तम्भकरिः स्तम्भकरी स्तम्भकारयः एवं। व्रीहिः भवति, व्रीहिः एव स्तम्भकरिः भवति। कोऽर्थः? स्तम्भ इति शब्दस्य तर्हि अस्माभिः अर्थः ज्ञातव्यः भवति। स्तम्भ नाम तृणविशेषः इति भवति। तत्र अ, वस्तुतः अन्येपि अर्थाः सन्ति, यथा गुल्मः, प्रकाण्डरहितवृक्षः, गुच्छः, गुत्सः, विटपः, परन्तु तृणः, तृणम् इत्यपि अर्थः भवति। किं भवति? यदा क्षेत्रात् वयं व्रीहिं प्राप्नुमः तदा यथा साक्षात् आपणात् वयं तण्डुलान् आनयामः, तथा क्षेत्रात् साक्षात् तण्डुलाः न खलु लभ्यन्ते। तण्डुलात् प्राक्तनी स्थितिः आवरणयुक्ता काचित् स्थितिः व्रीहिः इति उच्यते। तण्डुलस्य प्रतिबीजं, तण्डुलस्य उपरि प्रतिबीजम् एकः तृणविशेषः यः भवति तस्य आवरणं भवति, सा प्रकृतिः, निसर्गः, नाम तस्य धान्यस्य तथा उत्पत्तिः जायते। अतः तादृश तृणविशेषं करोति एषः व्रीहिः, व्रीहिः पुल्लिङ्गे। यदा तण्डुल तत्र षष्टिधान्यं भवति खलु, षष्टिधान्यं तदेव षष्ट्यां दिवसेषु सिद्ध्यति यद्धान्यं, षष्टिधान्यं यद्भवति तदा तत्र काचित् प्रक्रिया भवति, नाम व्रीहिः यः भवति ततः तण्डुलप्राप्तिं यावत्, अधुना तु यन्त्रैः सर्वं क्रियते, पूर्वं तु तत्र खलपूः भवति स्म, खलयान् इति हिन्द्यां वदन्ति, तत्र वृषभाणां चालनेन उपरिष्टात् विशेषं बध्नन्ति स्म, वृषभैः सह गोलाकारं तद्भ्रमति स्म, तृणं पृथक् भवति स्म, तण्डुलः पृथक्तया लभ्यते स्म। अधुना तु यन्त्राश्रितं सर्वम्। तर्हि एषः व्रीहिः तादृशः अस्ति यः स्तम्भं करोति, नाम अधिकं तत्र तृणं करोति इति। हम्म। एतद् अस्य उदाहरणस्य अर्थः, अयम् अस्य उदाहरणस्य अर्थः अवगन्तव्यः। इदानीं शकृत् इति उपपदे सति कृधातोः इन् प्रत्ययस्य उदाहरणं पश्यन्तु। शकृत्करि इति, तत्र शकृत् शब्दस्य अर्थः वस्तुतः साक्षात् अर्थः कोशेषु प्रसिद्धः अर्थः तु विष्ठा इति भवति, परन्तु प्राणिभिः
त्यज्यमानः मलविशेषः अपि शकृतपदवाच्यः भवति। विष्ठा मल गोबर कूड़ा कर्कट एवं शकृत् इति उच्यते। तर्हि शकृत् करोति इति तत्र विग्रहे शकृत् इति उपपदे आ, शकृत् नपुंसकलिङ्गे एषः शब्दः भवति, अतः शकृत् करोति इत्येव विग्रहः करणीयः। यथा जगत् जगति जगन्ति तद्वत् शकृत् शकृति शकृति शकृन्ति एवं रीत्या रूपाणि अत्र अवगन्तव्यानि। तर्हि शकृत् करोति इति विग्रहे शकृत् इति उपपदे कृधातोः इन् इति प्रत्ययं कृत्वा गुणादिगं कृत्वा शकृतकरि विभक्तिकार्यं कृत्वा शकृतकरिः इति रूपं सिद्धं भवति। परन्तु व्रीहिवत्सयोरिति वाच्यम् इति यद् वार्तिकं पठितं तेन अत्र वत्सार्थे एव एषः इन् प्रत्ययः भवति, नान्यथा। वत्सः नाम कः प्रकृते? वत्सः नाम गोवत्सः। हम्म? अतः नाम ऐसा बछड़ा, बछड़ा हिंदी में बोलते हैं गोवत्स को, यह प्रभूतं गोमयं ददाति एवं खलु। अतः तादृशः वत्सः शकृतकरिः वत्सः भवति इति। हम्म। एवम् अत्र द्वयोः उदाहरणयोः अर्थः अवगन्तव्यः। अग्रे पश्यन्तु। दलकृत्यं विचार्यते नाम वार्तिके व्रीहिवत्सयोः इति किमर्थमुक्तं तदेव पृच्छति। व्रीहिवत्सयोः किम् अर्थात् व्रीहिवत्सयोरिति वक्तव्यम् इति वार्तिके व्रीहिवत्सयोः इति अर्थद्वयं यदुक्तं यथा सङ्ख्यानियमेन अस्माभिः ययोः सम्बन्धः अत्र दृष्टः तत् किमर्थमुच्यते। हम्म, तर्हि तत्र उच्यते स्तम्भकारः शकृतकारः इति। नाम यत्र व्रीह्यर्थः नास्ति तत्र तु अण एव भविष्यति। स्तम्भं करोति इति स्तम्भकारः सः यः कोऽपि भवितुमर्हति। शकृतकारः यः वत्सः नास्ति, वत्स भिन्नः कश्चन काकः शृगालः इत्यादिः अस्ति, सः शकृतकारः भविष्यति। शकृतकरिः तु वत्सः एव भविष्यति, गोशावकः एव भविष्यति। एवं खलु। स्तम्भकारः नाम स्तम्भकरिः चेत् व्रीहिः एव तद् भिन्नः, तद्भिन्नं किमपि धान्यं यदि अस्ति यथा गोधूमः, गोधूमः अपि स्तम्भ नाम स्तम्भं त्यजति, तत्रापि तृणानि लभ्यन्ते, बीजं पृथक् क्रियते। अतः गोधूमः स्तम्भकारः भवितुमर्हति। एवम् अत्र अनयोः द्वयोः प्रत्युदाहरणयोः तत्र व्रीहिवत्सयोः अर्थः नास्ति इति कृत्वा एव अत्र अ, इन् इति प्रत्ययः न भवति, अपि तु अण एव भवति। यथा कुम्भकारः इति साधितं तद्वत् हेत्वादयः अर्थाः सन्ति यदि तथापि। एवम् अस्मिन् अस्य सूत्रस्य एषः विशेषः अत्र अवगन्तव्यः। अवगतं चेत् स्पष्टं चेत् वयम् अग्रिमं सूत्रमधुना पठामः। अग्रे सूत्रं भवति हरतेर्त्रितिनाथयोः पशौ इति। अस्य पदच्छेदं पश्यन्तु। हरतेः पञ्चमी विभक्तेः एकवचनान्तं भवति। धृतिनाथयोः सप्तमी विभक्तेः द्विवचनान्तं भवति। सप्तमी श्रूयते अतः तत्रोपपदं सप्तमी स्थम् इति स्वयमेव अप्लै भवति। पशौ एतदपि सप्तम्यन्तम् अस्ति। धृतिश्च नाथश्च धृतिनाथौ तयोः धृतिनाथयोः समीचीनम्। क्रियः हेतुताच्छिल्यानुलोमेषु इत्यतः ते हेतुताच्छिल्यानुलोमेषु इति अनुवर्तते।
क्रियः न अनुवर्तते किमर्थं यतः हरतेः इति हृ धातोः साक्षात् ग्रहणम् अत्र कृतम् अतः हरतेः इति ग्रहणात् क्रियः अत्र अनुवृत्तिः निवृत्ता भवति कर्मण्यण् इत्यतः कर्मणि सुविस्तार इत्यतः सुपि धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बद्धाः भवन्ति समीचीनं तर्हि सप्तम्यन्तं पदद्वयमस्ति सूत्रे एकं तु धृतिनाथयोः द्वितीयं च पशौ तत्र धृतिनाथयोः इति या सप्तमी श्रूयमाणा अस्ति सा सप्तमी उपपदसप्तमी तन्नाम तत्रोपपदं सप्तमी स्थम् इत्यनेन अतः धृतिनाथयोः इत्यनेन धृतिः धृति इति शब्दः उपपदत्वेन ग्राह्यः नाथ इति शब्दश्च उपपदेन ग्राह्यः पशौ इति सप्तम्यन्तं तु उपपदभूतम् अत्र नास्ति कथं व्याख्यानात् पशुः तु अत्र कश्चन कर्ता विवक्षितः हम्म? तल्लक्ष्यं दृष्ट्वा निर्णीयते पश्यन्तु सूत्रार्थं पश्यन्तु धृति नाथयोः उपपदयोः नाम एतद् द्वयम् उपपदभूतं यदा भवति तदा ह्रियः नाम ह्रिय इति यः धातुः अस्ति तस्मात् इन् स्यात् इन् इति प्रत्ययः भवति कदा पशौ कर्तरि यदा कश्चन कर्ता पशुः गम्यमानः भवति तदा इति सम्यक् अर्थः सूत्रस्य ज्ञातः अधुना उदाहरणं पश्यामः धृतिं हरतीति धृतिहरिः तर्हि अत्र धृति इति उपपदे सति हृय हरणे इति धातुः भवति स्तिपा निर्देशः अस्ति अत्र पश्यन्तु स्तिप प्रत्ययद्वारा निर्देशः अस्ति हरतेः यथा तत्र बभूव इति रूपसाधनसमये अभ्यास उकारस्य भूधातोः अभ्यास उकारस्य अकारादेशः क्रियते केन सूत्रेण भवतेरः इति सूत्रमस्ति भवतेः कोऽर्थः नाम भूधातोः तद्वद् प्रकृते अपि यथा तत्र स्तिप् प्रत्ययेन निर्देशः कृतः अस्ति तद्वद् प्रकृते अपि स्तिप् प्रत्ययेन निर्देशः कृतः अस्ति हृधातोः हरतेः इति जायते अतः हृधातोः अत्र इन् प्रत्ययः भवति स्तम्भशकृतोरिन् इत्यतः इन् इत्यनुवर्तते इत्युक्तं खलु हा तर्हि धृतिं हरति धृति हृ इन् इनः इ अवशिष्यते धातोः गुणः धृति हर इन् धृति हरिन् क्षन्तते इन् न इ नकारस्य तु लोपः भवति धृति हरि धृतिशब्दस्य कोऽर्थः अत्र व्याख्यानं पश्यन्तु धृतिः चर्मभस्त्रिका इति भस्त्रिका तर्हि भस्त्रिका इति शब्दस्य कः अर्थः भवति नाम चर्मणा निर्मितः स्यूत विशेषः हिंदी में बोलते हैं छोटी पोटली आजकल बहुत से लोग एक छोटा सा कपड़े का बैग लेकर के छोटा सा बैग है नहीं वो फोन के साइज का ही होता फोन ही उसमें आ सकता है तद्वत् पूर्वमपि धनं वा धान्यं वा अथवा नाणकानि स्थापयितुं वा अथवा जलं स्थापयितुं वा खाद्यं पेयं किमपि स्थापयितुं वा तथा चर्मणा निर्मिताः स्यूतविशेषाः भवन्ति स्म तद् भस्त्रिका इत्युच्यते हठयोगप्रदीपिकायां भस्त्रिका इति प्राणायामः अपि अस्ति कश्चन ईश्वरेण प्रदत्तयोः द्वयोः फुफ्फुसरूपयोः भस्त्रयोः व्यायामः श्वसनव्यायामः भवति येन विधिना सः विधिः भस्त्रिका इत्युच्यते अतः तत्र भस्त्रिका इति प्राणायामस्य नामकरणं कृतम् तर्हि ईश्वरेण कौ द्वौ फुफ्फुसौ दत्तौ फुफ्फुसः मीन्स लंग्स फेफड़े तो दो फेफड़ों के रूप में ईश्वर ने हमें भी दो भस्त्रिकाएं दी हैं अंदर अतः
तयोः श्वसनव्यायामः यया प्रक्रियया भवति सा प्रक्रिया भस्त्रिका प्राणायामः एवं रीत्या तत्तत् सन्दर्भे भस्त्रिका शब्दः बहुषु अर्थेषु प्रयुज्यते। हा? तस्मिन् अर्थे नाम चर्मणा निर्मित विशेषं यत् भस्त्रम् अथवा स्त्रीलिङ्गे अपि भवति चर्मणा निर्मिता या भस्त्रिका सा धृतिः इत्युच्यते। सम्यक्। तर्हि तत् हरति, तत् हर्तुं शीलं नाम स्वभावः अस्ति। हेतुताच्छिल्यानुलोम्यार्थाः भवन्ति खलु, तेषु यः कोऽपि अर्थः ग्राह्यः। हर्तुं शीलं यस्य सः कः भवति धृतिहरिः इति। सम्यक्। एतत् एकम् उदाहरणम्। अपरम् उदाहरणं नाथ इति उपपदे उदाहरणं पश्यामः। नाथ हरिः इति उदाहरणं साधयिष्यते। ततः पूर्वं नाथ शब्दस्य कः अर्थः इति कथयति। नाथः ना, नाथं नासारज्जुः नाथं नासारज्जुं हरति इति नाथ हरिः इति। हम्म? नाम नाथं भवति नासारज्जुः नाम नासा नाम नासिका एवं खलु। तर्हि पशूनां नासिकायां तत्र अ, रज्जुः स्थाप्यते। तेषां नासिकाच्छेदनं कृत्वा मध्ये रज्जुः स्थाप्यते पशूनां नियन्त्रणार्थम्। अन्यथा पशुषु बहु बलं भवति खलु। यदि शरीरबलप्रयोगः पशुभिः कृतः तर्हि तु मानवं शृङ्गेण ताडयित्वा पशुः धावति, मारयति। परन्तु मानवः तु धूर्तः, तस्य बुद्धिबलम् अधिकम् अस्ति। अतः सः पशूनां नासिकाच्छेदनं कृत्वा तत्र रज्जुं स्थापितवान्। हिंदी में बोलते हैं नकेल, नकेल डाल दी, नासारज्जु। तर्हि एवं नासारज्जुं हरति यः पशुः, वृषभः, गौः, अन्यो वा उष्ट्रो वा, तादृशः पशुः नाथहरिः भवति। एवं खलु। तर्हि नाथं हरति। नाथ इति उपपदे हृधातोः इन् प्रत्यये सति नाथ हरिः इति रूपं सिद्धं भवति। पश्वर्थः गौः, वृषभः, उष्ट्रः इत्यादयः अर्थाः। उपरि अपि धृतिहरिः एषः कश्चन शुनकः पशुः भवति। शुनकः अपि कश्चन पशुः खलु। नाम तदेव चर्मभस्त्रिका कुत्रचित् चर्मखण्डविशेषः अथवा चर्मभस्त्रिका कुत्रचित् पतिता दृष्टा, उत्थाप्य हरणं कृत्वा नयति। एवमेव नासारज्जुं तत्र अ, स्वीकृत्य नयति। नाम नासारज्जोः हरणं नाम अत्र अर्थः नयति इति। एवं खलु। नाम इदानीं कश्चन पशुः यदा तत्र स्तम्भेन सह बद्धः आसीत्, स्तम्भेन, स्तम्भ इति न स्तम्भ महाप्राण भ भ स्तम्भेन बद्धः आसीत्, परन्तु कथञ्चित् ततः त्यक्तः अथवा निर्गतः अथवा स्वयमेव विनिर्मुक्तः, विमुक्तः ततः। ततः नासारज्जु तु तत्र तेन सह एव लग्ना अस्ति। अतः तां रज्जुमपि सः स्वीकृत्य गच्छति। तादृशः पशुः नाथहरिः इति उच्यते इति अभिप्रायः। हा, यदि तु पश्वर्थः नास्ति तर्हि तु इन् इति न भवति। तदा तु क्रियो हेतुताच्छिल्यान् लोमेषु इत्यनेन तप्रत्ययः भवति इति। अतः उच्यते पशौ किं धृतिहरः नाथहरः वस्तुतः। अत्र तु पाठभेदं पश्यामि कुत्रचित् क्षणं। धृतिहरः नाथहरः इति कथयति। अण् प्रत्ययः भवति न यस्मिन् पशौ इति अर्थे नास्ति, अण् कर्मणि अण् इति अण् भवति वा? अत्र एकक्षणं पाठभेदः द्रष्टव्यः। अहं क्वचित् पाठभेदं पश्यन्नस्मि। हरतेर्धृतनाथयोः पशु। एकक्षणं। हरतेर्धृति हरतेर् हर हरतेर्धृति
हरतेर्धृतिनाथयोः पशौ काशिकायां प्रत्युदाहरणं पश्य पशाविति धृतिहारः धृतिहारः नाथहारः सिद्धान्तकौमुद्यापि पाठभेदं पश्यामः धृतिहारः नाथहारः सम्यक् तर्हि एषः पाठः परिवर्तनीयः हा, अत्र एषः पाठः सम्यक् नास्ति इति भाति अत्र तर्हि धृतिहारः इति करणीयम् नाथहारः कर्मण्यणित्यनेन अणि सति एवं भवति अतः पुस्तके दोषः अस्ति इति वास्तवम्। इति वक्तव्यं यतः व्याख्यायां प्रत्युदाहरणविषये चर्चा नास्ति नाथहरीति उक्तं पशुविशेषे रूढोऽयम् इत्युक्तं ततः अग्रिमं सूत्रम् आरब्धम् तत्त्वबोधिन्यां तु एषः सामान्यविषयः न भवति तत्त्वबोधिनी तु प्रौढव्याख्या भवति कर्मणि तु नास्ति अस्तु तर्हि पाठ टेक्स्चुयल् क्रिटिसिसम् इत्यस्य विषयः अस्ति एषः अत्र पाठः सम्यक् नास्ति अस्माभिः अन्यत्र द्वित्रिषु स्थलेषु हारः इति पाठः दृष्टः काशिकायामपि अतः धृतिहारः नाथहारः इत्येव अत्र प्रयुक्तः अतः दोषेण कदापि पशुभिन्नाय धृतिहरः धृतिहरिः इति न वक्तव्यम् कदाचित् यः न जानीयात् सः चिन्तयेत् अरे मम कृते विशिष्य विशेषणं दत्तं धृतिहरिः यदि जानीयात् व्याकरणं पठित्वा तर्हि चिन्तयेत् अरे अहं शुनकः अस्मि किम् एवमेव नाथ हरिः इति न वक्तव्यम् अन्यथा कस्यचन पुरुषस्य कृते नाथ हरिः इति उक्तं यदि तर्हि कष्टं भविष्यति सः वृषभः भविष्यति अतः पशुभिन्नः यः कोऽपि सः धृतिहारः नाथहारः इति भवति इति अत्र अवगन्तव्यम् समीचीनम् तर्हि अग्रिमं सूत्रं पठामः किं वदन्ति अस्तु महोदय, समयः अस्ति वा? हा, तर्हि अस्मिन् सूत्रे मन्ये कोऽपि प्रश्नः न स्यात् यदि स्यात् पृच्छन्तु यः यत् पठितं सूत्रं हरतेर्धृतिनाथयोः पशु अग्रे सूत्रमस्ति फले ग्रहीरात्मम्भरिश्च अस्य सूत्रस्य पदच्छेदं पश्यामः सूत्रे फले ग्रहिः इति प्रथमाविभक्तेः एकवचनान्तमस्ति आत्मम्भरिः इति प्रथमाविभक्तेः द्विवचनान्तमस्ति च इति अव्ययपदं भवति समस्तपदमत्र नास्ति फले ग्रही आत्मम्भरिः इति पृथक् पृथक् समस्तपदद्वयम् अस्ति हम्म, तदेव प्रकृते हेत्वादयः ये अर्थाः सन्ति तेषाम् अनुवर्तनं भवति धातोः प्रत्ययः परश्चैते अधिकाराः यथावत् पूर्ववत् सम्बध्यन्ते अत्र अनयोः द्वयोः शब्दयोः निपातनं कृतम् अस्ति फले ग्रहिः इत्यस्य आत्मम्भरिः इत्यस्य च शब्दस्य इन् प्रत्ययान्ततया निपातनं कृतं वर्तते समीचीनम् तर्हि तत्र प्रस्तौति उदाहरणं फलानि गृह्णाति इति फले ग्रहिः फलं च बहुविधं भवति लौकिकं पारलौकिकं सूक्ष्मं स्थूलम् एवं खलु तादृशफलं गृह्णाति नाम तादृशफलस्य ग्रहणं करोति यः सः फले ग्रहिः भवति पुल्लिङ्गे हरिशब्दवत् रूपाणि स्त्रीलिङ्गे अपि रूपाणि भवितुमर्हन्ति स्त्रीलिङ्गे मतिशब्दवत् रूपाणि भविष्यन्ति तावदेव प्राक्तनेषु अपि इन् प्रत्ययान्तेषु समीचीनं तर्हि अत्र किं किं निपात्यते तत् कथयति ग्रन्थकारः पश्यन्तु निपातनं च सिद्धप्रक्रियस्य निदर्शनं निपातनं भवति इति पूर्वं पठ्यते हा, उपपदस्य क्षन्तव्यम् उपपदस्य एदन्तत्वं
ग्रहेः इन् प्रत्ययश्च निपात्यते कुत्र कस्मिन् शब्दे फले ग्रहिः इत्यत्र नाम फलानि गृह्णाति किमस्ति उपपदं फल इति शब्दः उपपदभूतः अथवा फलानि इति द्वितीयान्तं पदम् उपपदम् अस्ति तादृश उपपदे सति ग्रह उपादाने इति धातोः इन् प्रत्ययः भवति अतः फल ग्रह इन् फलग्रहिन् तर्हि पूर्वपदं यदस्ति फल फलानि तत्र च मूलशब्दः यः अस्ति फल तस्य एदन्तत्वमपि निपात्यते नाम एकारान्तादेशः अपि अनेन सूत्रेण निपात्यते अतः फले ग्रहिः इति सिद्ध्यति सम्यक् अतः फले ग्रही इत्यत्र इति समासे फले इति सप्तम्यन्तमिव दृश्यते अतः अलुक् समासः अत्र स्यात् इति तथा न अस्ति उपपदसमासः एव परन्तु फले ग्रहिरात्मं भरिश्च इति सूत्रेण तत्र निपातनेन तत्र एकारान्तता श्रूयते हम्म? भवतां स्वाध्यायः फले ग्रहिः भवतु इति आचार्यः शिष्याणां कृते वक्तुं शक्नोति नाम स्वाध्यायः यः क्रियमाणः अस्ति सः फलं गृह्णातु फले ग्रहीः भवतु तत् तत्र फलं किं नाम स्वाध्यायस्य किं फलं भवितुम् अर्हति तदेव ज्ञानप्राप्तिः एवं खलु हा अपरः शब्दः कः निपातितः आत्मं भरिः तत्र विग्रहं पश्यन्तु आत्मानं बिभर्ति इति आत्मं भरिः सम्यक् केवलम् आत्मनः एव पोषणं करोति भ्रिय पोषणार्थकः धातुः भवति भरणे भ्रियभरणे केवलम् आत्मनः एव भरणं करोति आत्मनः एव पोषणं करोति परोपकार इत्यादि से कुछ मतलब नहीं है एवं खलु अ, तादृशः जनः आत्मं भरी भवति हम्म? अपना उल्लू सीधा करो दुनिया जाए भाड़ में इति भवन्ति खलु केचन जनाः अतः तादृशः आत्मं भरयः भवन्ति आत्मनः एव भरणं कुर्वन्ति हम्म? तर्हि अत्र पूर्वपदम् आत्मानम् इति भवति तत्र मूलशब्दः आत्मन् इति भवति आत्मन् भृ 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 बिभर्ति तत्र कः धातु भृञ तस्य भृ इति अवशिष्यते इन् प्रत्ययः भवति धातोः गुणः भवति अर् भर् भर् इ भरि हा, तर्हि कथयति आत्मनः नाम पूर्वपदमत्र यद्वर्तते तस्य आत्मनः मुमागमः भ्रियः इन् भ्रिय धातोः च इन् इति प्रत्ययः समीचीनं तर्हि किं भवति आत्मन् भृ इन् इति स्थिते न लोपः प्रातिपदिकान्तस्य इत्यनेन आत्मनित्यस्य नकारस्य लोपः भवति आत्म इति एतस्य च मुमागमः अपि भवति मुमः मु अवशिष्यते आत्म म धृ इ हा धातुः गुणः उरण्डपरः इत्यादिकं भवति आत्म म भरि मकारस्य मोनुस्वारः इत्यनेन अनुस्वारः भवति पुनश्च अनुस्वारस्य इपरसवर्णः इत्यनेन तस्य मकारस्य तस्य अनुस्वारस्य एषः मकारः एव लभ्यते अतः आत्मं भरिः इति रूपं सिद्धं भवति समीचीनम् दुष्टार्थोऽपि अत्र भवितुमर्हति उत्तमार्थोऽपि भवितुमर्हति यः यमनियम दमशमादिभिः ब्रह्मज्ञानेन आत्मनः भरणं पोषणं करोति सः अपि आत्मं भरी भवितुमर्हति यः केवलं धनधान्यादिना स्वार्थपूर्त्या आत्मनः स्वस्य आत्मन् शब्दः बहुषु अर्थेषु प्रयुज्यते ईश्वरांशविशेषः अन्तः यः उत्पन्नः यः अस्ति अस्मासु चेतनाविशेषः सः अपि आत्मा आत्मा नाम स्वयं स्वस्य यत्किमपि वर्तते तद् सोऽपि आत्मा भवति हम्म। अतः तस्य पोषणं करोति बाह्यैः पदार्थैः परोपकारभावना नास्ति स्वस्य एव पोषणं करोति सोऽपि आत्मं भरी भवितुम् अर्हति एवं प्रयोगः विशिष्टः एषः भवति समीचीनम् इदानीम् अत्र कश्चन पूर्वपक्षः
तत्र फले ग्रहिरात्मं भरिः इत्येव सूत्रं करणीयम्। चग्रहणं कुतः? च ग्रहणस्य किमपि प्रयोजनमत्र नास्ति। व्यर्थं चग्रहणं। तर्हि व्यर्थं सत् इदं चग्रहणं ज्ञापयति यतत्र अन्यस्मिन् अपि कस्मिंश्चित् उपपदे सति भृधातोः इन् प्रत्ययः निपातयितुम् इष्यते सूत्रकारेण। नाम एतादृशाः अन्येऽपि प्रयोगाः सन्ति, एतद्द्वयमेव न इति। तदेव कथयति चात् कुक्षिं भरिः इति। कुक्षिः नाम उदरम्। उदरस्य भरणं करोति यः सम्यक् भुक्त्वा, उदरं पूरितं पर्याप्तम्, एवम् उदरस्य भरणं यः करोति सः कुक्षिं भरिः भवति। तर्हि कुक्षि इति उपपदे सत्यपि भृधातोः इन् प्रत्ययः भवति। कुक्षि इति शब्दस्य मुमागमः च भवति। एतत् सर्वमपि च ग्रहणेनैव सिद्ध्यति। तादृशाः प्रयोगाः सन्ति। अतः लाघवेन पाणिनिना तु एकः मार्गः दर्शितः। नाम फले ग्रहिरात्मं भरि इत्यादयः अपि शब्दाः भवन्ति, तेषां निपातनम् अवगन्तव्यं। च ग्रहणेन भवन्तः एतादृशाः अन्ये विशिष्टप्रयोगाः सन्ति, यदि तान् अपि निपातयन्तु, तत्रापि पूर्वपदं किमपि स्वीकृत्य भृधातोः इन् प्रत्ययं कुर्वन्तु। अपेक्षितं चेत् मुमागमपि कुर्वन्तु। अतः कुक्षिं भरिः इत्यादयः ये प्रयोगाः सन्ति तानपि साधयन्तु इति। समीचीनम्। इदं चग्रहणस्य प्रयोजनं तत्र भवति। इदानीम् अत्र कञ्चन विशेषं कथयति। चान्द्रास्तु आत्मोदरकुक्षिष्विति पेठुः। पेटु इति नास्ति, पेठुः अत्र लेखनदोषः अस्ति। अन्यथा पेटू, हिंदी में पेटू उसको बोलते हैं जिसको, जिसके मटके जैसा, घड़े जैसा एक बड़ा पेट होता है, खा खा करके जिसने बढ़ा रखा होता है उसे पेटू बोलते हैं। परंतु तत्र महाप्राण पेटू ट, अत्र तु क्षन्तव्य, तत्र अल्पप्राण ट, अत्र तु महाप्राण पेठु लिटः प्रयोगः अस्ति। पठधातोः लिट् लकारस्य प्रथमपुरुषस्य बहुवचनम् इदं पेठुः। हम्म? अ, पपाठ पेठ पेठतुः पेठुः एवं रूपाणि भवन्ति। हा, तर्हि चान्द्रायण चान्द्रव्याकरणमेकं वर्तते, एवं खलु। ऐन्द्रं चान्द्रम् एतादृशः एतादृशाः अन्येपि, एतादृशानि अन्यानि अपि व्याकरणानि सन्ति, श्रुतानि काशकृत्स्नव्याकरणं, भोजव्याकरणं, बहूनि व्याकरणानि सन्ति। परन्तु पाणिनिसूर्यस्य पुरतः, पाणिनिव्याकरणसूर्यस्य पुरतः अन्येषां व्याकरणानां तथा महत्त्वं न भवति। कुतः? तेषां सम्पूर्णता नास्ति। अस्तु, आगच्छन्तु। चान्द्राः ये सन्ति, यथा वयं पाणिनीयाः तद्वत् चान्द्राः अपि सन्ति, चान्द्रव्याकरणानुयायिनः। ते तु आत्मोदरकुक्षिष्विति पेठुः। नाम अत्र सूत्रं ते एवं पठितवन्तः। किम्? आत्मोदरकुक्षिषु ध्रियः। नाम आत्मनुपपदे, उदर उपपदे, कुक्षि इति उपपदे च तत्र किं भवति? भृधातोः इन् प्रत्ययं पठितवन्तः। अतः ते आत्मं भरिः इति प्रयोगं साधितवन्तः मुमागमं कृत्वा। अपि च उदरं भरिः, आत्मोदरः उदरं भरिः इति प्रयोगमपि साधितवन्तः। कुक्षिं भरिः इति च प्रयोगं साधितवन्तः। सम्यक्। अतः तेषां व्याकरणानुसारं यदि पश्यामः तर्हि कश्चन मुरारिः इति नामकः कविः स्वस्मिन् काव्ये एकत्र उदरं भरिः इति प्रयोगं करोति। हम्म? करं भर एक पश्यामः। ज्योत्सनाकरम्भमुदरं भरयश्चकोराः। ज्योत्सना करम्भम् उदरं भरयः चकोर। अत्र विशेषेण तु प्रसङ्गः अस्य काव्यस्य एव दृष्ट्वा ज्ञायेत। प्रकृते एकः प्रयोगः अस्ति, नाम एते चकोराः उदरं भरयः सन्ति।
चकोराः उदरं भरय नाम उदरम् उदरस्य भरणं कुर्वन्ति एते चकोराः, अतः तेन उदरं भरय इति प्रयोगः मुरारिणा कृतः अस्ति। सः प्रयोगः चान्द्रव्याकरणेन सिद्ध्यति, अतः तैः उदरशब्दः अपि उपपदत्वेन पठितः अस्ति इति। एवं खलु इति अत्र विशेषः। तस्य विशेष तस्य नाम मुरारी इत्याख्यस्य कवेः प्रयोगस्य साधनाय प्रकृते चान्द्रव्याकरणस्य अपि समालोचनं कृतवान् अस्ति भट्टोजीदीक्षितः। वस्तुतः यदि एषः मुरारिः शिष्टः, यत् शिष्टलक्षणम् उक्तम् अस्ति भाष्यकारेण, तर्हि तु पाणिनेः फले ग्रहिरात्मं भरिश्चेत्यत्र चग्रहणेनैव उदरं भरि इति प्रयोगः अपि साधनीयः, यथा कुक्षिं भरि इति साध्यते न वा। अतः चान्द्रादीनाम् अपेक्षा नास्ति एवं खलु। नाम पाणिनिं व्याकरणं समग्रव्याकरणमेव। यदि शिष्टः न, तर्हि अस्तु चान्द्रमते भवतु मुरारिप्रयोगसमर्थनम्। अत्र व्याख्याता किं कथयति इत्यपि किञ्चित् पश्यामः। मुमागम इति एतत् जातं, चात् कुक्षिं इति जातं भाष्ये। भ्रियः कुक्षात्मनोर्मुम् इति वक्तव्यम्। अस्तु, एतत् स्यादन्वयः फले ग्रहिः स्यादवन्ध्यः फले ग्रही इति वृक्षपर्याये अमरः, तर् वृक्षपर्यायशब्देषु अमरकोशे तथा पठितम् अस्ति। उभौ आत्मं भरिः कुक्षिं भरिः सोदरपूरके इति वर्गे अमरकोशेन उक्तं वर्तते। नाम आत्मनः भरणं करोति यः, कुक्षेः भरणं करोति यः, स सोदरपूरके मतलब अपना ही पेट भरना जो जानता है, दूसरे के पेट की तो चिंता नहीं करता है, तादृशः भवति कुक्षिं भरी अथवा आत्मं भरी इति विशेषनिघ्नवर्गे अमरकोशकारः उक्तवान् अस्ति। उदरम भरी शब्दम समर्थयितुमाह, नाम उदरम भरी शब्द का समर्थन करने के लिए कहा, क्या कहा, चांद्रास्त्विति तद्विवरणम् अस्माभिः पठितमेव। किं चान्द्राः तु एवमेवं कथयन्ति। तत्र च मया मदीया दृष्टिः उक्ता, भवन्तः तत्र कथञ्चिदपि समन्वयनं कर्तुं शक्नुवन्ति। मम दृष्टिः का नाम, यदि एषः मुरारिः शिष्टः तर्हि फले ग्रहिरात्मं भरिश्च इत्यत्र च ग्रहणेनैव एषः अपि प्रयोगः ग्राह्यः। अन्यथा अस्तु चान्द्रायण व्याकरणं स्वीकृत्य उदरं भरिः इति प्रयोगस्य सिद्धिं कुर्मः। अहं तु पाणिनीयेन उदरं भरि इति प्रयोगः न सिद्ध्यति इति न वदामि। पाणिनीयं व्याकरणं समग्रम् अस्ति, अत्र च ग्रहणेन यथा कुक्षिं भरि इति साधितं तथा किम् उदरं भरि इति न सिद्ध्येत वा, सिद्ध्येत, परन्तु तदेव मुरारिः शिष्टः न वा इति आदौ आलोचनीयम्। शिष्टः एव स्यात्, अशिष्टं कथयितुं मम अधिकारः नास्ति। तथापि अस्तु, चान्द्रेणापि तत्र चिन्ता कृता वर्तते, चिन्तनं कृतं वर्तते, अतः तस्यापि मतमत्र स्वीकुर्मः। एतदेव अत्र विशेषः भवति। अत्र कोऽपि प्रश्नश्चेत् उपस्थापनीयः, अन्यथा वयं मङ्गलमुखेन अद्यतनपाठम् उपसंहरामः। नमस्कारः महोदय, श्रूयते वा? आं श्रूयते महोदय, श्रूयते वा? श्रूयते श्रूयते। तत्र आ, कि- किमर्थं तत्र पुनः वक्तव्यं? हेतुसूत्रम् अस्ति किल तत्र, हेतुताच्छील्य अनुलोम्योषु इति अर्थे। तत्र तु स्तम्भ न, क्षम्यताम्, फले ग्रही इति भवितुमर्हति किल। इन् प्रत्ययः पुनः सूत्रं किमर्थं रचितम्? हेतुताच्छील्येन लोमेषु इत्यनेन इन् प्रत्ययः न भवति खलु, सः उत्सर्गः अस्ति खलु, तेन तु टप् त प्रत्ययः। प्रत्यय, क्षम्यतां, त प्रत्ययः भवति। इन् तत्र तु इन् प्रत्ययः। अपेक्षितः ओ, ओके, अस्तु इति अस्ति। किञ्च अस्तु। केषुचन तत्र शब्देषु हा, विशेषतया निपातनम् अपेक्षितं, फले ग्रहीत्यत्र एकारान्तता अपेक्षिता, निपातं सत्यम्। आत्मं भर्ति आत्महरि इत्यत्र मूमागमः अपेक्षितः। मुमागमः केन सूत्रेण भवति महोदय? केनापि न, अत्र निपातनेन एव सिद्ध्यति। ओ, निपातनेन भवति। अस्तु अस्तु, तर्हि हरते धृतिनाथयोः पशो एतत्तु एकस्य पदस्य कृते
तत्र सूत्रं रचितं प्रारभति पदद्वयं धृति। पदद्वयमस्ति अत्र तु हा फले गृहीरात्मं भरिश्च इति सूत्रेण तु पञ्चपदानि भवन्ति किल तत्र फले गृही साक्षात् सूत्रे तु पदद्वयमेव अस्ति, फले ग्रहिः च आत्मा हा इति। च सत्यं च ग्रहणेन कुक्षिं भरिः इत्यभिसिद्ध्यति। न, कुक्षिभरि उदरं भरि अपि भवति न उदरं भरिः तदेव चान्द्रमतं पुरस्कृत्य, परन्तु मम मते, आचार्यस्य जयकृष्णस्य मते च ग्रहणेनैव कुक्षिं भरिः इत्यपि सिद्ध्यति इति अस्ति। तथापि अस्तु, न श्रुतं महोदय चान् पुनः वदति वा पुनः अस्तु तदेव चान्द्रमते उदरं भरिः इत्यपि सिद्ध्यति, परन्तु मम मते, नाम जयकृष्णस्य मते, चग्रहणेनैव यथा कुक्षिं भरीति साधितं तद्वत् उदरं भरिः इत्यपि साधयितुं शक्नुमः। तथापि चान्द्रव्याकरणे एषः विचारः कृतः तत्रापि, अतः तस्यापि वयं सादरं ग्रहणं कुर्मः, क्लेशः नास्ति। आम् आं महोदय धन्यवादः अस्तु, तर्हि मङ्गलाचरणं कुर्मः। ॐ आम् श्रौन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टुह्यमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो न ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च अस्माकं क्रमे वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य पञ्चत्रिंश एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।